ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः। वरवरद सर्वजनमे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः। शिवशक्त्यैकरूपिण्ये नमः। ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमः। मुगिलचल्लवेणुगोपाल दत्तात्रेय नमः। ओम द्रां दत्तात्रेय नमः। ओम श्री गुरुभ्यो नमः। శ్రీ గురు స్తోత్రాలు గురు గీత ప్రథమోధ్యాయ. శ్రీ గురుభ్యో నమ. హరి ఓం. హంసాభ్యాం పరివృత్త పత్రకమలయ దివ్యై జగత్కారణం విశ్వోత్కేటమనేకదేహ నిలయం స్వచ్ఛందమానందకం ఆద్యంతైకమఖండచిద్ధనరసం పూర్ణం ధ్యానంతం శుభం ప్రత్యక్షాక్షర విగ్రహం గురుపదం ధ్యాయేద్విభుం శాశ్వతం. అథ ప్రథమోధ్యాయః. అచించావ్యక్తరూపాయ నిర్గుణాయ గుణాత్మనే సమస్తజగదాధారామూర్తయే బ్రహ్మణే నమః. ఋషయౌ ఊచూచుః సూతసూతమహాప్రాజ్ఞ నిగమాగమపారగా గురుస్వరూపమస్మాకం బ్రూహి సర్వమలాపహం. యస్య శ్రవణమాత్రేణ దేహీ దుఃఖాదిముచ్యతే येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे. यत्प्राप्य न पुनर्जयाति नरसंसारबन्धनं तदाविधं परं तत्त्वं व्यक्तव्यमधुना त्वया गुहाद्गुह्यतमं सारं गुरुगीता विशेषतः तत्प्रसादाश्च श्रोतव्या तत्सर्वं ब्रूहि सूतनः. इति सम्प्रार्थितः सूतो मुनिसङ्गै मुहुर्मुहुः कुतूहलेन महता प्रोवाच मधुरं वचः. सूत उवाच शृणोध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगग्नीं गीतां मातृस्वरूपिणीं. पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्पमन्दिरे अत्यन्तसुन्दरे व्याघ्राजिने समासीनं सुकादिमुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणे क्वचित्. प्रणम्रवदनाशस्वन् नमस्कुर्वन्तमादरात् दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छति. पार्वत्युवाच ओं नमो देवदेवेश परात्पर जगद्गुरो त्वां नमस्कुर्वते भक्त्या सुरासुरनराः सदा. विधिविष्णुमहेन्द्राद्यैर्वन्द्यः खलु सदा भवान् नमस्करोषि कस्मै त्वं नमस्काराश्रयः किल. दृष्ट्वैतत्कर्म विपुलम् आश्चर्यप्रतिभाति मे किमेतन्न विजानीहं कृपया वद मे प्रभो. भगवन् सर्वधर्मज्ञा व्रतानां व्रतनायकं ब्रूहि मे कृपया शम्भो गुरुमाहात्म्यमुत्तमं. तेन मार्गेण भो स्वामिं देहि ब्रह्ममयो भवेत्. तत्कृपां कुरु मे स्वामिन्
नमामि चरणौ तव इति सम्प्रार्थितस्य स्वन्महादेवो महेश्वरः आनन्दभरितस्वान्ते पार्वतीमिदमब्रवीत् श्रीमहादेव उवाच न वक्तव्यमिदं देवी रहस्यातिरहस्यकं न कस्यापि पुरा प्रोक्तं त्वद्भक्त्यर्थं वदामि तत् मम रूपासि देवि त्वा देवी त्वमतस्तत्कथायामि ते लोकोपकारकः प्रश्नो न केनापि कृतः पुरा यस्य देवे परा भक्तिर्यथा देवे तथा गुरौ तस्यैते कथिता ह्यद्धा प्रकाशन्ते महात्मनः यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुस्मृतः विकल्पां यस्तु कुर्वेत स नरो गुरुतल्पगः दुर्लभं त्रिषु लोकेषु तच्छृणुष्व वदाम्यहं गुरुब्रह्म विना नान्यः सत्यं सत्यं वरानने वेदशास्त्रपुराणानि चेतिहासादिकानि च मन्त्रयन्त्रादिविद्यानां मोहनोच्चाटनादिकं शैवशक्तागमादीनि ह्यन्ये च बहवो मताः अपभ्रंशसमस्तानां जीवानां भ्रान्तचेतसां जपस्तपो व्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थं भवेत् प्रिये गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लाभार्थं प्रयत्नस्थो कर्तव्यश्च मनीषिभिः गूढा विद्या जगन्माया देहश्चाज्ञानसम्भवः विज्ञानं यत्प्रसादेन गुरुशब्देन कदच्यते यदङ्घ्रिकमलद्वन्द्वं द्वन्द्वतापनिवारकं तारकं भवसिन्धोश्च तं गुरुं प्रणमाम्यहं देहि ब्रह्म भवेद्यस्यात् यस्मात् तत्तत्कृपार्थं वदामि तत् सर्वपापविशुद्धात्मा श्रीगुरुपादसेवनात् सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरोपादोदकं पीत्वा शेषं शिरसि धारयन् शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः गुरोपादोदकं सम्यक् संसारार्णवतारकम् अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरोपादोदकं पिबेत् गुरुपादोदकं पानं गुरोरुच्चिष्टभोजनं गुरुमूर्ते सदा ध्यानं गुरोर्नाम सदा जपः स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं यत्पादाम्बुजरेणुर्वैकोऽपि संसारवारिधौ हेतुबन्धाय तेनाथं देशिकं तमुपास्महे यदनुग्रहमात्रेण शोकमोहौ विनश्यतः तस्मै श्रीदेशिकेन्द्राय नमोऽस्तु परमात्मने यस्मादनुग्रहं लब्ध्वा महदज्ञानमुत्सृजेत् तस्मै श्रीदेशिकेन्द्राय नमश्चाभीष्टसिद्धये काशीक्षेत्रं निवासश्च जाह्नवीचरणोदकं गुरुर्विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चयः गुरुसेवादया प्रोक्ता देहस्यादक्षयो वटः तत्पादं विष्णुपादं स्यात्
तत्र दत्तमनस्ततं गुरुमूर्तिं स्मरे नित्यं गुरोर्नाम सदा जपेत् गुरोराज्ञां प्रकुर्वीता गुरोरन्यं न भावयेत् गुरुवक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरोर्ध्यानं सदा कुर्यात् कुलस्त्री स्वपतिं यथा स्वाश्रमं च स्वजातिं च स्वकीर्तिं गुच्चिवर्धनम् एतत्सर्वं परित्यज्य गुरुमेव समाश्रयेत् अनन्या चिन्तयन्तो ये सुलभं परमो सुखं तस्मात् सर्वयत्नेन गुरोराराधनं कुरु गुरुवक्त्रे स्थिता विद्या गुरुभक्त्या च लभ्यते त्रैलोक्ये स्फुटवद्दारो देवर्षि पितृमानवाः गुकारश्चान्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः गुकारश्चान्धकारस्तु ऋकारस्तन्निरोधकृत् अन्धकारविनाशित्वात् गुरुरित्यभिधीयते गुकारो भवरोगस्य ऋकारस्तन्निरोधकृत् भवरोगहरत्वाच्च गुरुरित्यभिधीयते गुकारश्च गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारोऽस्ति परं ब्रह्म मायाभ्रान्तिविमोचकम् एवं गुरुपदं श्रेष्ठं देवानामपि दुर्लभम् आहाहूः गणैश्चैव गन्धर्वाद्यैश्च पूजितं ध्रुवं तेषां च सर्वेषां नास्ति तत्त्वं गुरोः परं गुरोराराधनं कुर्यात् स्वजीवत्वं निवेदयत् आसनं शयनं वस्त्रं वाहनं भूषणादिकं साधकेन प्रदातव्यं गुरुसन्तोषकारणं कर्मणा मनसा वाचा सर्वदा राधयेत् गुरुं दीर्घदण्डं नमस्कृत्य निर्लज्जो गुरुसन्निधौ शरीरमिन्द्रियं प्राणमर्धस्वजनबान्धवान् आत्मदारादिकं सर्वं सद्गुरुभ्यो निवेदयेत् गुरुरेको जगत्सर्वं ब्रह्म विष्णु शिवात्मकं गुरोः परतरं नास्ति तस्मात्त्वं पूजयेत् गुरुं सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेत् गुरुं यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं स एव सर्वसम्पत्तिः तस्मात् सम्पूजयेत् गुरुं कृमिकोटिभिराविष्टं दुर्गन्धमलमूत्रकं श्लेष्मरक्तत्वचामां सैर्नद्धं चैतद्वरानने कृमिकोटिभिराविष्टं दुर्गन्धकुलदूषितम् अनित्यं दुःखनिलयं देहं विद्विवरानने संसारवृक्षमारूढाः पतन्ति नरकार्णवे यस्थानुद्धरते सर्वान् तस्मै श्रीगुरवे नमः गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः
अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः। स्थावरं जङ्गमं व्याप्तं यत्किञ्चित् सचराचरं त्वं पदं दर्शितं येन तस्मै श्रीगुरवे नमः। चिन्मयव्याप्तिव्यापितं सर्वं त्रैलोक्यं सचराचरम् असित्वं दर्शितं येन तस्मै श्रीगुरवे नमः। निमिषान्निमिषार्धाद्वा यद्वाक्याद्वै विमुच्यते स्वात्मानं शिवमालोक्य तस्मै श्रीगुरवे नमः। चैतन्यं शाश्वतं शान्तं व्योमातीतं निरञ्जनं नादबिन्दुकलातीतं तस्मै श्रीगुरवे नमः। निर्गुणं निर्मलं शान्तं जङ्गमं स्थिरमेव च व्याप्तं येन जगत्सर्वं तस्मै श्रीगुरवे नमः। स पिता स च मे माता स बन्धुः स च देवता संसारमोहनाशाय तस्मै श्रीगुरवे नमः। यत्सत्त्वेन जगत्सत्यं सत्त्वं यत्प्रकाशेन भाति तत् यदानन्देन नन्दन्ति तस्मै श्रीगुरवे नमः। यस्मिन् स्थितिमिदं सर्वं भाति यद्भानरूपतः प्रियं पुत्रादि यत्प्रीत्या तस्मै श्रीगुरवे नमः। येनेदं दर्शितं तत्त्वं चित्तचैत्यादिकं तथा जाग्रस्वप्नसुषुप्त्यादि तस्मै श्रीगुरवे नमः। यस्य ज्ञानमिदं विश्वं न दृश्यं भिन्नभेदतः तदैकरूपरूपाय तस्मै श्रीगुरवे नमः। यस्य ज्ञातं मतं तस्य मतं यस्य न वेदसः अनन्यभावभावाय तस्मै श्रीगुरवे नमः। यस्मै कारणरूपाय कार्यरूपेण भाति यत् कार्यकारणरूपाय तस्मै श्रीगुरवे नमः। नानारूपमिदं विश्वं न केनाप्यस्ति भिन्नतः कार्यकारणरूपाय तस्मै श्रीगुरवे नमः। ज्ञानशक्तिसमारूढ तत्त्वमाला विभूषिणे भुक्तिमुक्तिप्रदात्रे च तस्मै श्रीगुरवे नमः। अनेकजन्मसम्प्राप्त कर्मबन्धविदाहिने ज्ञानानलप्रभावेन तस्मै श्रीगुरवे नमः। शोषणं भवसिन्धोश्च दीपनं शरसम्पदां गुरोः पादोदकं यस्य तस्मै श्रीगुरवे नमः। न गुरोरधिकं तत्त्वं न गुरोरधिकं तपः न गुरोरधिकं ज्ञानं तस्मै श्रीगुरवे नमः। मन्नाथः श्रीजगन्नाथो मद्गुरु श्रीजगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्रीगुरवे नमः। गुरुरादिरणादिश्च गुरुः परमदैवतं गुरुमन्त्रसमो नास्ति तस्मै श्रीगुरवे नमः। एक एव परो बन्धुर्विषमे समुपस्थिते गुरुः सकलधर्मात्मा तस्मै श्रीगुरवे नमः। गुरुमध्ये स्थितं विश्वं विश्वमध्ये स्थितो गुरुः गुरुर्विश्वं न चान्योऽस्ति तस्मै श्रीगुरवे नमः। भवारण्यप्रविष्टस्य दिग्मोहभ्रान्तचेतसः येन सन्दर्शितः पन्दाः तस्मै श्रीगुरवे नमः। तापत्रयाग्नितप्तानाम् अशान्तप्राणिनां मुदे गुरुरेव परा गङ्गा तस्मै श्रीगुरवे नमः। अज्ञानेनाहिनाग्रस्ताः प्राणिनस्तान् चिकित्सकः विद्यास्वरूपो भगवान्
तस्मै श्रीगुरवे नमः। अज्ञानसर्पदस्थानां प्राणिनां कश्चिकित्सकः सम्यज्ञानमहामन्त्रा वेदिनं सद्गुरुविना हेतवे जगतामेव संसारान्नवशेतवे प्रभवे सर्वविद्यानां संभवे गुरवे नमः। ध्यानमूलं गुरोर्मूर्तिः पूजामूलं गुरोपदं मन्त्रमूलं गुरोर्वाक्यं मुक्तिमूलं गुरोकृपा सप्तसागरपर्यन्त तीर्थस्नानफलं तु यत् गुरोपादोदबिन्दोश्च सहस्रांशेन तत्फलं शिवेरुष्टे गुरुस्त्राता गुरौरुष्टेन कश्चन लब्ध्वा कुलगुरुं सम्यक् गुरुमेव समाश्रयेत्। मधुलुब्धो यदा भृङ्गः पुष्पात् पुष्पान्तरं व्रजेत् ज्ञानलुब्धस्तदा शिष्यो गुरुर्गुर्वन्तरं व्रजेत्। वन्दे गुरुपदद्वन्द्वं वाङ्मानातीतगोचरं श्वेतरक्तप्रभाभिन्नं शिवशक्त्यात्मकं परम्। गुकारं च गुणातीतं रूकारं रूपवर्जितं गुणातीतमरूपं च यो दध्यात् स गुरुः स्मृतः। अत्रिनेत्रः शिवः साक्षात् द्विबाहुश्च हरिस्मृतः यो चतुर्वदनो ब्रह्मा श्रीगुरुः कथितप्रिये। अयं मयाञ्जलिर्बद्धो दयासागरसिद्धये यदनुग्रहतो जन्तु चित्रसंसारमुक्तिभाग्। श्रीगुरोः परमं रूपं विवेकचक्षुरग्रतः मन्दभाग्येन पश्यन्ति अन्धाः सूर्योदयं यथा। कुलानां कुलकोटीनां तारकस्तत्र तत्क्षणात् अतस्तं सद्गुरुं ज्ञात्वा त्रिकालमभिवादये। श्रीनाथचरणद्वन्द्वं यस्यां दिशि विराजते तस्यां दिशि नमस्कुर्यात् भक्त्या प्रतिदिनं प्रिये। साष्टाङ्गप्रणिपातेन सुवन्नित्यं गुरुं भजेत् भजनास्थैर्यमाप्नोति स्वस्वरूपमयो भवेत्। द्वौभ्यां पद्म्यां च जानुभ्यां उरसा शिरसा दृशा मनसा वचसा चेति प्रणामोऽष्टाङ्ग उच्यते। तस्यै दिशि सततमञ्जलिरेष नित्यं प्रक्षिप्यतां मुखरितैर्मधुरैः प्रसूनैः। जागर्ति यत्र भगवान् गुरुचक्रवर्ती विश्वस्थितिप्रलयनाटकनित्यसाक्षी अभ्यस्तैर्व्याधिप्रदैर्दुष्करैः प्राणायामशतैरनेककरणैः दुःखात्मकैर्दुर्जयैः यस्मिन्नभ्युदिते विनश्यति बली वायुः स्वयं तत्क्षणात् प्राप्तुं तत्सहजस्वभावमनिशं सेवेत कैकैकं गुरुम्। ज्ञानं विना मुक्तिपदं लभ्यते गुरुभक्तितः गुरोः समानतो नान्यः साधनं गुरुमार्गिणां। यस्मात् परतरं नास्ति नेति नेतीति वै श्रुतिः। मनसा वचसा वचसा चैव सत्यमाराधयेत् गुरुं। गुरो कृपाप्रसादेन ब्रह्म विष्णु महेश्वरा सामज्यमभजन् सर्वे सृष्टिस्थित्यन्तकर्मणि। देवकिन्नरगन्धर्वाः पितृयक्षास्तु तुम्बुरः मुनयोऽपि न जानन्ति गुरुशुश्रेषणे विधिं। तार्किकाश्चान्दसाश्चैव दैवज्ञा कर्मटा प्रिये लौकिकास्ते न जानन्ति गुरुतत्त्वं निराकुलं। महाहंकारगर्वेण ततो विद्याबलेन च भ्रमन्ति चास्मिन् संसारे घटीयन्त्रं यथा पुनः।
यज्ञिनोऽपि न मुक्ता स्युः न मुक्ता योगिनस्तदा तापसा अपि नो मुक्ता गुरुतत्त्वात् पराङ्मुखा न मुक्तास्तु च गन्धर्वा पितृयक्षास्तु चारणाः ऋषयः सिद्धदेवाद्या गुरुसेवा पराङ्मुखा इति श्रीस्कन्दपुराणे उत्तरखण्डे उमामहेश्वरसंवादे श्रीगुरुगीतायां प्रथमोऽध्यायः सम्पूर्णम्।